शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा वसोधि जातो वनस्पतिस्थव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु बाह्या लक्ष्मीः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा देव सखः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवर्धिन् ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा फलाञ्जेष्टामलक्ष्मीर्नाशयाम्यम् अभूतिमसमृद्धिम् च सर्वान् ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा नित्यपुष्टाङ्गरेशिनीम् ईश्वरेकम् सर्वभूतानां तामियोपक्वये श्रियं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्म्यै नमः स्वाहा शोणागं रोमन्नस्य महिश्रे श्रेयताञ्जनः ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा प्रजाभूतामयी सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा मातरं श्रियं वासय मे कुले ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा सूर्यां हिरण्मयीं लक्ष्मी जातवेदो ममावह ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा पिङ्गलां पद्मालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा यस्य हिरण्यं प्रभोदङ्गावो दास्योऽश्वान् विन्देयं पुरुषाणं श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा महादेव्यै च विद्महे विष्णुपत्नी च धीमहि ॐ श्रीं ह्रीं श्रीं कमले कमलालये प्रसीद प्रसीदा श्रीं ह्रीं श्रीं महालक्ष्मी नमः स्वाहा।